शिवसूत्रविवृत्तिः प्रथमः प्रकाशः चैतन्यम् आत्मा ज्ञानं बन्धः योनिवर्गः कलाशरीरम् ज्ञानाधिष्ठानं मातृका उद्यमो भैरवः शक्तिचक्रसन्धाने विश्वसंहारः जागृत स्वप्न सुषुप्त भेदे तुर्या भोग संवित् ज्ञानं जागृत स्वप्नो विकल्पः अविवेको माया सौषुप्तम् तृतय भोक्ता वीरेशः विस्मयो योग भूमिकाः इच्छाशक्तिरुमा कुमारी दृश्यं शरीरम् हृदये चित्तसंघातात् दृश्य स्वापदर्शनम् शुद्ध तत्त्वानुसन्धानाद्वा पशुशक्तिः वितर्क आत्मज्ञानम् लोकानन्दः समाधिसुखम् शक्तिसन्धाने शरीरोत्पत्तिः भूतसन्धान भूतपृथक्त्व विश्वसङ्घटः शुद्धविद्यादया चक्रेष्वत्वसिद्धिः महाह्रदानुसन्धानान् मन्त्रवीर्यानुभवः द्वितीय प्रकाशः सहजविद्योदाख्यः चित्तं मन्त्रः प्रयत्नः साधकः विद्याशरीरसत्ता मन्त्ररहस्यं गर्भे चित्तविकासो विशिष्टो विद्यास्वप्नः विद्यासमुत्थाने स्वाभाविके खेचरी शिवावस्था गुरुरूपायाः मातृका चक्रसम्बोधः शरीरं हविः ज्ञानम् अन्नं विद्यासंहारे तदुत्थत स्वप्नदर्शनम् तृतीय प्रकाशः विभूतिस्पन्दाख्यः आत्मा चित्तं ज्ञानं बन्धः कलादीनां तत्त्वानां विवेको माया शरीरे संहारः कलानां नाडी संहार भूतजय भूतकैवल्य भूतपृथक्त्वानि मोहावरणात् सिद्धिः मोहजयादनन्ता भोगा सहज विद्याजयः जाग्रद्द्वितीयकरः नर्तकात्मा रंगोन्तरात्मा प्रेषकाणीन्द्रियाणि धीवशात् सत्त्वसिद्धिः सिद्धस्वतन्त्रभावः
यथा तत्र तथान्यत्र विसर्गस्वभाव्याद् बहिः स्थितेस्तथिस्थितिः बीजवधानम् आसनस्थः सुखं हृदे निमज्जति स्वमात्रा निर्माणमापादयति विद्याविनाशे जन्मविनाशः कवर्गादिषु महेश्वर्याद्यः पशुमातरः त्रिषु चतुर्थं तैलवदासेच्यम् मग्नः स्वचित्तेन प्रविशे मध्येवर्प्रसरः प्राणसमाचारे समदर्शनम् मात्रासु स्वप्रत्ययसन्धाने नष्टस्य पुनरुत्थानम् शिवतुल्यो जायते शरीरवृत्तिर्वृतम् कथाजपः दानमात्मज्ञानम् यो विपस्थो ज्ञाहेतुश्च स्वशक्तिप्रचयो अस्य विश्वम् शिथितिलयौ तत्प्रवृत्तावप्यनिरासः संवेत्रभावात् सुखासुखयोर्बहिर्मननम् तद्विमुक्तस्तु केवली मोहप्रतिसंहतस्तु कर्मात्मा भेदतिरस्कारे सर्गान्तरकर्मत्वम् करणशक्तिः स्वतोऽनुभवा त्रिपदाद्यनुप्राणनम् चित्तस्थितिवच्छरीरकरणबाह्येषु अभिलाषात् बहिर्गतिः संबाह्यस्य तदारूढप्रमते तत्क्षयाज्जीवसंक्षयः भूतकञ्चुकी तदा विमुक्तो भूयः पतिसमः परः नैसर्गिकप्राणसम्बन्धः नासिकान्तरमध्यसंयमा किमत्र सव्यापसव्यसौषुम्नेषु भूयः स्यात् प्रतिमीलनम् ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय।